नमो नमो महोदया। कुण्डलं नेत्रं विशालं प्रसन्नाननं नीलकण्ठं मृगाधीश प्रियं शङ्करं भजामि। नमो नमः। सर्वेभ्यो नमो नमः। तर्हि सादरं नमस्कारः सर्वेभ्यः। उत्तरप्रदेश संस्कृतसंस्थानं निरन्तरम् अखिलेरपि उत्तरप्रदेशे संस्कृतस्य ध्वजं समन्वयितुं विविधाः योजनाः अधुना सञ्चालयति। तासु अन्यतमा काचित् विशिष्टा ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजना सा तस्याः एव अन्तर्गतानाम् अधुना जुलै मासस्य बौद्धिकसत्रम् इदम् आयोज्यते। सत्रे अस्मिन् भवतीनां च हार्दं स्वागतम् अभिनन्दनम्। अद्य अस्माकं सौभाग्यं वर्तते यत् संस्कृतस्य परम विदुष्यः अस्मन् मध्ये समागताः सन्ति। डॉक्टर अनुराधा दुबे महोदयाः। एताः महोदयाः सनातन धर्म सरस्वती विद्या बालिका इंटर कॉलेज लखीमपुर मध्ये प्रवृत्तिपदम् अलङ्कुर्वन् सन्ति। अत्र भवतीनाम् अभिनन्दनम्। अस्तु, तर्हि अधुना अग्रिमे क्रमे संस्थानगीतिकायै अनुष्ठा भगिनीं निवेदयामि। अनुष्ठा भगिनी। नमो नमः सर्वेभ्यां शुभसन्ध्यां। संस्थानगीतिका। श्रुतिशारभारविचारहारं निग्राहय प्रतिपरमरम् निज संस्कृतिं जनमोहिनीं संवर्धयत् कविकुलकरम् ऋषिमुनिमहापुरुषादिभूषित संस्कृतं जनय श्रुतम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमाद्भुतम् वसुधाधिकवियकमनीय रचना सारिकं गुरिमन्दिरम् भवभूति पंचम वेद भारत भाव भावन चंदिरम कवि कालिदास कला कलापं दर्शयत् कवि संस्थितम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमाद्भुतम् प्रकृतिकवित्वविकासकां मृदुपारिकां विभावकं पुरुषार्थपरसर्जकं प्रदेशिकं गुरुदर्शकम् भाषा प्रसारण धर्मलीनमलौकिकं बुधिभावितम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमाद्भुतम् योग प्रयोग पुरोहित ऋषुराष्ट्रवैभव निन्द्रान्तिमीरित चक्षुषां धृतमेव नेत्र विमोचकम् साहित्य दर्शन मूलवृत्ति नवीन कवि गुणशोधकम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेश जमाद्भुतम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेश जमाद्भुतम्। नमो नमः सर्वेभ्यः। अस्तु, धन्यवादाः भगिनी। पुनः अधुना ध्येयमन्त्राय अहं रश्मि भगिनीं निवेदयामि। ध्येयमन्त्रं वदन्तु इति। नमो नमो सर्वेभ्यां। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा
ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानम् आहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् नमो नमो धन्यवादाः धन्यवादाः भगिनी। अस्मिन्नेव क्रमे प्रणतिभावैर्व्याहरामः स्वागतं शुभवन्दनम् एतेन भावेन सह एव समागतानां स्वागतं कर्तुं प्रशिक्षकं श्रीमन्तं महेन्द्र मिश्र महोदयं निवेदयामि। स्वागतं वृत्तकथनं च कुर्वन्तु। निराकारमोङ्कार मूलं तुरीयं गिरा ज्ञानगोतीता मीशं गिरीशं करालं महाकाल कालं कृपालं करालं महाकाल कालं कृपालं गुणागार संसार पारं नतोऽहं गुणागार संसार पारं नतोऽहम्। सादरं धन्यवादाः। उत्तर प्रदेश संस्कृत संस्थानेन ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजनायाः अंगत्वेन संचालितानां कक्षाणां माध्यमेन प्रेरणासत्रं समायोज्यते। तस्य अंतर्गते आयोजिते कार्यक्रमे अस्मिन् भवतीनां च हार्दं स्वागतम् अभिनन्दनं व्यवहरामि। अद्य अस्माकं महत् सौभाग्यं यत् संस्कृतस्य परम विदुषी अस्मन्मध्ये समागताः सन्ति। संस्कृत समुपासकेभ्यः श्रीमत्यै डॉक्टर अनुराधा दुबे महोदयायै अहं हार्दं स्वागतं करोमि, अभिनन्दनं करोमि। एषा भगिनी सनातन धर्म संस्कृत बालिका इंटर कॉलेज लक्ष्मीपुरे प्रवक्ता रूपेण कार्यरता अस्ति। विगत 15 वर्षेभ्यः संस्कृत भारत्यामपि सक्रिय रूपेण कार्यकर्त्री पदम् अलङ्करोति। एतस्याः महोदयायाः सम्मानेन संस्कृत कुटुम्बम् इति नाम्नः पुरस्कारः अपि दीयते। महोदयाया विविध शोधे अपि पत्रिकाणां मध्ये एतस्याः यत् भवति न आर्टिकल तदपि प्रकाशितं जातम्। एषा भगिनी अत्र आगता, ये अत्र प्रशिक्षकाः सन्ति तेषां बहु साहाय्यमपि कृतवती। अग्रजा सादृशी अस्माकं भगिनी, अहं भगिन्याः हार्दं स्वागतम् अभिनन्दनं व्याहरामि। सत्रस्य प्रेरणादायकेभ्यः अस्मत् संरक्षकेभ्यः माननिदेशकेभ्यः श्रीमन्तः विनय श्रीवास्तव महोदयेभ्यः अपि हार्दं धन्यवादं स्वागतम् अभिनन्दनं च। संस्कृतेन सञ्चालितायाः समस्त संभाषण योजनायाः यः परिवेक्षकं करोति तस्मै योजना सर्वेक्षकाय श्रीमन्तं भगवान सिंह चौहान वर्येभ्यः अपि हार्दं स्वागतम् अभिनन्दनम्। समग्र प्रशिक्षणं येषां नेतृत्वे भवति तादृशः अस्माकं प्रशिक्षण प्रमुखेभ्यः सुधिष्ठकुमार मिश्र महाभिज्ञभ्यः अपि हार्दम् अभिनन्दनं स्वागतम्। योजना समन्वयने, कक्षा प्रबन्धने, मार्गदर्शने निरन्तरं निरतेभ्यः प्रशिक्षण समन्वयकेभ्यः श्रीमन्त धीरज मैठाणी महोदयः, श्री दिव्यरंजन महोदयः, पुनः श्रुषि भगिनी राधा शर्मा इति एतेभ्यः हार्दं स्वागतम् अभिनन्दनं व्यवहराम्यहम्।
सत्रे अस्मिन् सत्रसञ्चालने सहकृत्वेभ्यः श्रीमती सविता भगिनी, सविता मौर्य भगिनी, एतेभ्यः अपि स्वागतं व्यवहराम्यहम्। कार्यक्रमे मङ्गलाचरणं, गीतिका, प्रतिभाप्रदर्शनम् इत्यादिषु ये भागग्रहणं कृतवन्तः अस्माकं कक्षायाः प्राणभूताः, अस्माकं प्रशिक्षकाः, तेषामपि हार्दं स्वागतम्, अभिनन्दनं। पुनः एकवारं सर्वेषां स्वागतम्, अभिनन्दनं व्यवहरामि। नमो नमः। जयतु संस्कृतं, जयतु भारतम्। भ्रात्रे बहुशः धन्यवादाः। अस्मिन्नेव क्रमे अतिथि महोदयायाः भाषणं भवति। इतः पूर्वम् एकम् अनुभवकथनम् अस्ति। अनुभवकथनाय अहं अधुना सुमन गोयल भगिनी आह्वयामि। सर्वेभ्यो नमो नमः। वयं श्रीमान आदित्ययोगीनाथस्य ऋणी स्मः। तेषाम् एव कृपा अस्ति यत् वयं सर्वे गृहं भूत्वा अपि संस्कृतं पठामः। संस्कृतसंस्थानस्य एषा योजना बहु उत्तमा अस्ति। अत्र सर्वेषां कृते सौविध्यमस्ति यत् समयस्य यदा अनुकूलता भवति तस्मिन् समये वयं पठितुं शक्नुमः। अपि च यावत् इच्छन्ति, यस्य शिक्षकस्य इच्छन्ति तावत् तस्य शिक्षकस्य च वारं वारम् अपि कक्षायां पठितुं शक्नुवन्ति। अहं स्वयमेव गत 6 मासेभ्यः वारं वारं सत्रं करोमि। यावत् पठामि तावत् स्पष्टता भवति। मम मनसि बहु उत्साहः अस्ति यत् मम सदृशः गृहिण्यः अपि अत्र पठित्वा संस्कृतस्य प्रचारं प्रसारं कृत्वा संस्कृतमातुः आराधनं कर्तुं शक्नुवन्ति। अतः मम विश्वासः अस्ति यत् संस्थानस्य एतादृशेन प्रयासेन सम्पूर्णविश्वे सर्वेषां मुखेषु संस्कृतम् अवश्यमेव भविष्यति। एकवारं पुनः वयम् उत्तरप्रदेश संस्कृत संस्थानस्य तथा च मुख्यमंत्री महोदयस्य धन्यवादं कुर्मः। सर्वेभ्यो धन्यवादः। अस्तु, धन्यवादाः भगिन्यै। अधुना सः समयः आगतः यस्य प्रतीक्षा औत्सुक्येन वयं सर्वे कुर्वन्तः स्मः। अहं नाधिकं विलम्बे संस्कृतस्य परं विदुषीम् अस्मन्मध्ये समागता देववाणी समुपासिका अस्ति श्रीमती डॉक्टर अनुराधा महोदया भगिनी। सादरं निवेदयामि यत् स्वीयेन आशीर्वचनेन अस्मान् अभिषिञ्चन्तु। महोदय। सर्वेभ्यो नमो नमः। ध्वनि श्रूयते? आम्, श्रूयते सम्यक् रूपेण। सानन्दमानन्द वने वसन्तम् आनन्दकन्दं हतपापवृन्दम् वाराणसीनाथ मम नाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये। श्रीविश्वनाथं शरणं प्रपद्ये। विद्यायाः अधिष्ठात्री देवता भगवान शिवं प्रणम्य माता सरस्वतीं प्रणमामि।
उत्तर प्रदेश संस्कृत संस्थानेन आयोज्यमाणायाम् एषा योजनायां सर्वप्रथमं तु महत् सौभाग्यस्य विषयः यत् योजना अन्तर्गते एव आमुखपटले एव सर्वेषां दर्शनं भवति। सर्वप्रथमं तु अनुजः महेन्द्रः बहुदिनानि पश्चात् एतस्य दर्शनं जातम् अस्मिन् आमुखपटले। तो धन्यवादः व्यवहरामि सविता भगिन्यै। तो एक परम विषयः संस्कृतम्। अद्यतन यद् विषयः मया प्रदत्तं तद् विषयः अस्ति आयुर्वेदिक भाषा संस्कृतम्। तो संस्कृतं पूर्वं किं? तो वयं सर्वे अपि जानीमः संस्कृतदेवभाषा आर्यभाषां जनयति भिन्न भिन्न रीत्या संस्कृतगानं सर्वे कुर्वन्ति। किन्तु यद् भवति तत् संस्कृते करोति। इदानीं सर्वे भवन्ति आधुनिककाले संस्कृतस्य तादृशः प्रचार प्रसारः भवति। तस्य कारणात् एव इदानीं विभिन्नाः क्रियाः विभिन्नाः योजनाः। तु आयुर्वेदस्य संस्कृतभाषायां तदेव स्थानं वर्तते यद् स्थानम् अस्माकं शरीरे शिरोभागस्य अस्ति। ब्रह्मवैवर्तपुराणे इदं लिखितम् अस्ति यद् आयुर्वेदः पञ्चमवेदरूपेण स्वीक्रियते। अस्माकं यद् शारीरिक स्वास्थ्यं भवति तत्सर्वम् आयुर्वेदे एव वर्णितं भवति। महर्षि सुश्रुतेन अपि आयुर्वेद शब्दस्य निर्वचनं कृतमस्ति, लिखितं वर्तते आयुर्विद्यते अनेन इति आयुर्वेदः। अर्थात यस्मात् ग्रंथात् अस्माभिः आयुः प्राप्यते, आरोग्यं प्राप्यते, तदेव आयुर्वेदः कथ्यते। आचार्य चरकेन अपि लिखितमस्ति धर्मार्थकाममोक्षाणाम् आरोग्यं मूलमुत्तमम्। धर्मार्थकाममोक्षाणाम् आरोग्यं मूलमुत्तमम्। रोगास्तस्यापहर्तारः श्रेयसो जीवितस्य च। अर्थात अस्माकं रोगस्य ये अपहर्तारः विषयाः सन्ति ते सर्वमपि आयुर्वेदे प्राप्यते। तो एवं प्रकारेण चतुर्विध पुरुषार्थानां मूलं यदस्ति तद् आयुर्वेदम् एव वर्तते। पुनः विश्वे समस्त वाङ्मयस्य यद् मूलम् अस्ति तदपि संस्कृतभाषायां निहितम्। यद् किमपि अस्ति तत्सर्वं संस्कृतभाषायाम् एव अस्माभिः प्राप्यते। संस्कृतवाङ्मये एव सर्वेषां समस्यानां समाधानं विभिन्नेषु वेदेषु तद् ज्ञानं वर्तते अस्ति। इदानीं वयं संस्कृतं यदि पठामः चेत् सर्वं ज्ञानम् अस्माभिः स्वीकर्तुं शक्यते। अस्मिन् परम् एकम् इतोपि अस्ति। वर्तमान समये यदि वयं पश्यामः ये अभिभावकाः सन्ति ते कैरियर निर्माणार्थं विभिन्नाः विषयाः बालान् पाठयन्ते। कोऽपि वाणिज्यं पाठयति, कोऽपि विज्ञानं पाठयति, कोऽपि कलावर्गं पाठयति, किमपि पाठयन्त्येव। तेषां चिन्तनं भवति अस्माकं बालाः अग्रे भवेयुः, समाजे पृष्ठे न भवेयुः, तेषां मानसिकता। किन्तु यदि तेषां चरित्रनिर्माणं न भविष्यति तो मया चिन्तनं भवति सर्वाः सफलता विफलाः एव भवन्ति। यदि समाजे नागरिकाः सुसंस्कृताः न भविष्यन्ति तो तेषां भौतिकस्तरं भौतिकसंसाधनं तादृशापि वर्धमानः भवेयुः, किन्तु यदि संस्कारपक्षः दुर्बलः भविष्यति चेत् तेषाम् उन्नतिः सम्यक् रूपेण भवितुं न शक्यते। तो अतः किमपि बालः पठेत्, किमपि विषयं पठेत्, किमपि वर्गं पठेत्, किन्तु संस्कृतस्य पुस्तकम् एकम् अवश्यं पठेयुः, जीवनपर्यन्तं पठेयुः। न किमपि लभ्यते तो भगवद्गीतायाः श्लोकद्वयमेव प्रतिदिनं पठेयुः, किन्तु अवश्यं पठनीयम्। एतादृशी मानसिकता बालानां हृदयेषु भवेत्। एतस्मात् कारणात् अभिभावकानाम् अपि दायित्वं वर्धते, यतोहि एते बालाः एव अग्रे भविष्ये राष्ट्रनिर्मातारः भविष्यन्ति। यदि अस्माकं भावी पीढ़ी संस्कृतनिष्ठा न भविष्यति, संस्कारनिष्ठा न भविष्यति तो अस्माकं राष्ट्रं पुनः विश्वगुरुपदं कथं प्राप्स्यति। तो तन्निमित्तं
मम निवेदनं सर्वेषां कृते कि स्वयं अपि संस्कृतं पठन्तु, बालान् अपि संस्कृतं पाठयन्तु, स्वकीय वातावरणं यद् भवति तद् संस्कृतमयं निर्वापयन्तु इति एव मनोभावना इति निवेदनम् इति उक्त्वा अहं विरमामि। जयतु संस्कृतं, जयतु भारतम्। धन्यवादाः भगिनी, बहुशः धन्यवादाः। अत्र रश्मि महोदयायाः उत्साहं पश्यन्तु। नहीं, बहुत अच्छा बोला है, इसलिए बहुत अच्छा लगा सुन करके। अस्तु, अधुना सत्रमिदं किमस्ति, अनुराधा भगिनी अस्मान् सर्वान् स्वोद्बोधनेन अभिषिञ्चितवती। सादरं धन्यवादं व्यवहरामि। भवदीय मार्गदर्शनं वयं सर्वेपि अस्यां कक्षायां ये उपस्थिताः भवन्ति ते सर्वेपि पाठेयरूपेण स्वीकृत्य कार्यं करिष्यन्ति इति पुनः भवत्याः धन्यवादः भगिनी। पुनः धन्यवादं धन्या अस्माकं एषा परम्परा अस्ति यद् कार्यक्रमस्य अन्ते सर्वेषां धन्यवादः करणीयः भवति। तो अधुना धन्यवाद ज्ञापनाय अहमेव स्वयमेव उपस्थिता अस्मि। कार्यक्रमस्य प्रारम्भे सरस्वती वन्दना कृतवती प्रांशी भगिनी, तस्याः धन्यवादनं करोमि। पुनः च सरस्वती मातुः अनुकम्पया अस्माकं बौद्धिकसत्रे वक्तृरूपेण उपस्थित आसीत् अस्माकं भगिनी डॉक्टर अनुराधा दुबे भगिनी। तस्याः भगिन्याः अपि वारं धन्यवादं करोमि, यत् तस्याः कृपया वयं सर्वेपि उद्बोधनं प्राप्तवन्तः, प्रेरणां प्राप्तवन्तः। अहं विश्वासं कर्तुं शक्नोमि यत् भवत्याः प्रेरणया एते सर्वे स्वस्य जीवने परिवर्तनं पुनः करिष्यन्ति। संस्कृतमातुः समाराधने स्वस्य समयम् अपि दास्यन्ति। महेन्द्र भ्राता किमपि वक्तुम् इच्छति? अहं स्वागतं। छात्रान् एतत् वक्तुमिच्छामि। महोदयायाः विषये अहं बहु किमपि उक्तवान्। सा विशिष्टता नास्ति, एका इतोपि विशिष्टता अस्ति। महोदयायाः गृहं संस्कृतगृहमस्ति। गृहे ये जनाः निवसन्ति ते सर्वे संस्कृतेन वदन्ति। महोदयायाः पुत्री देववाणी दिव्यवाणी संस्कृतेन एव वदन्ति। बालाः अपि अधुना तु लघवाः एव सन्ति, परञ्च तेपि संस्कृतेन वदन्ति। अस्माकं महोदयः ओङ्कारमहोदयः अपि संस्कृतेन वदन्ति, कमलमहोदयः अपि संस्कृतेन वदन्ति। अस्माकम् अनुजा भगिनी अस्ति, भगिन्याः भगिनी अनुजा भगिनी, सापि संस्कृतेन वदति। सर्वे ये जनाः सन्ति गृहे सर्वे संस्कृतेन एव वदन्ति। बालादारभ्य वृद्धपर्यन्तं संस्कृतगृहं संस्कृतकुटुम्बम् इति। जी भगिनी वक्तुमिच्छति? अस्तु, धन्यवादः भ्राता। यत् मम उद्गारम् अहं न वक्तुं शक्नोमि तत् सर्वं महेन्द्र भ्राता उक्तवान् एव। धन्यवादः भ्रात्रे, पुनः धन्यवादाः। तो एतादृशी भगिनी अस्ति अस्माकम् अनुराधा भगिनी, तस्याः वारं स्वागतं, धन्यवादाः अपि। अस्तु, धन्यवादः वारं मास्तु। एतत् मम सौभाग्यं यत् भवती माम् आमुखपटले आहूतवती, सर्वेषां दर्शनं जातं। पुनः अहं विदुषी नास्मि संस्कृतस्य छात्रा अस्मि। जीवनपर्यन्तं छात्रा एव भवितुम् इच्छामि। राष्ट्रकल्याणाय सर्वदा तत्परा एषा भगिनी भवति एव।
संस्कृत मातु आराधने एव। तो पुनः पुनः यदा कदा आवश्यकता भविष्यति पुनः भविष्ये अपि प्रेरणासत्राय भवत्याः आगमनं भवेत् इति आशामहे वयम्। अस्तु, धन्यवादः भगिनी। पुनः संस्थानद्वारा सञ्चाल्यमानः अस्याः योजनायाः सर्वेक्षकाय भगवान् सिंह चौहान महोदयाय अपि धन्यवादं ज्ञापयामि। अस्माभिः सह अहर्निशं संलग्नाः ये भवन्ति, आवश्यकतानुसारं सर्वदा मध्ये मध्ये अस्माकं मार्गदर्शनम् अपि यच्छन्ति, तादृशः अस्माकं समन्वयक महोदय धीरज मैठाणी महोदयाः, तेषामपि धन्यवादं करोमि। सह समन्वयक रूपेण अस्माकं सहयोगिनौ राधा भगिनी, दिव्यरञ्जनौ च, एतेषामपि धन्यवादं करोमि। अस्मिन् सत्रे सहयोगिरूपेण ये प्रतिभागं कृतवन्तः तेषां सर्वेषां कृते धन्यवादं ज्ञापयामि। अस्तु, पुनः अस्माकं मुख्यरूपेण सहयोगं कृतवान् अद्य महेन्द्र भ्राता, तस्य कृते प्रमुखतया धन्यवादं करोमि। धन्यवादः भ्रात्रे। पुनः अस्मिन्नेव क्रमे धन्यवादानन्तरं अधुना एव नेतु भगिनी कल्याणमन्त्रं करिष्यति, तो तस्याः कृते अपि पूर्वमेव धन्यवादं ज्ञापयामि।